ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। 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 ॐ षण्मुखाय विद्महे
स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि
तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ
षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि
तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्। ॐ षण्मुखाय विद्महे स्वामिनाथाय धीमहि तन्नः गुरुगुहः प्रचोदयात्।